नमामि दूतं रामस्य सुखदं च सुरध्रुवं पीनरुत्तमहाबाहुं सर्वशत्रुनिवारणं नानारत्नसमायुक्तं कुण्डलादिविराजितं सर्वादिभीष्टदातारं सतां वै दृढमाहवे वासिनं चक्रतीर्थस्य दक्षिणस्थे गिरौ सदा तुङ्गाम्बोधितरङ्गस्य वातेन परिशोभिते नानादेशगतैः सद्भिः सेव्यमानं नृपोत्तमैः धूपदीपादिनैवेद्यैः पञ्चकाद्यैः च शक्तितः भजामि श्रीहनुमन्तं हेमकान्तिसमप्रभं व्यासतीर्थयतेन्द्रेणां पूजितं प्रणिधानतः त्रिवारं यः पठेन्नित्यं स्तोत्रं भक्त्या द्विजोत्तमः वाञ्छितं लभतेऽभीष्टं षण्मासाभ्यन्तरे खलु पुत्रार्थी लभते पुत्रं यशार्थी लभते यशः विद्यार्थी लभते विद्यां धनार्थी लभते धनं सर्वदा मास्तु सन्देहो हरिः साक्षी जगत्पतिः ह्यः करोत्यत्र सन्देहं स याति नरकं ध्रुवम् इति श्रीव्यासराजविरचितं यन्त्रोद्धारक हनुमत्स्तोत्रं सम्पूर्णम्।